श्रीमद् वाल्मीकि रामायणम् अयोध्याकाण्डं द्विसप्ततितमः सर्गः. टू पेजेस् आर् संथिङ्ग् लैक् दट् मिस्सिङ्ग्. अप् टु 18th श्लोक इस् मिस्सिङ्ग् इन् द बुक्. ऐ डोण्ट् नो, इट्स् ओके. 19th श्लोक आन्वर्ड्स् स्टार्टिङ्ग्. एतत् सुरुचिरं भाति पितुर्मे शयनं पुरा, शशिने वामलं रात्रौ गगनं तोयदात्यये. तदिदं न विभात्यद्य विहीनं येन विहीनं तेन धीमता, व्योमेव शशिनाहीनम् अप्शुष्क इव सागरः. बाष्पमृत्सृज्य कण्ठेन स्वात्मना परिपीडितः, प्रच्छाद्य वदनं श्रीमद्वस्त्रेऽस्त्रजयतां वरः. तमार्तं देवसङ्काशं समीक्ष्य पतितं भुवि, विकृतमिव सालस्य स्कन्धं परशुना वने. माता मातङ्गसङ्काशं चन्द्रार्कसदृशं सुतम् उत्तापयित्वा शोकार्तं वचनं छेदमब्रवीत्. उत्तिष्ठोत्तिष्ठ किं शेषे राजन्नत्र महायशः, त्वद्विदा न हि शोचन्ति सन्तः सदसि सम्मताः. दानयज्ञातिकारा हि शीलश्रुतितपोनुगा, बुद्धिस्ते बुद्धिसम्पन्न प्रभेवार्कस्य मन्दिरे. सरुदित्वा चिरं कालं भूमौ परिविवृत्य च, जननी प्रत्युवाचेदं शोकै बहुभिरावृतः. अभिषेक्ष्यति रामं तु राजा यज्ञं नु यक्ष्यते, इत्यहं कृतसङ्कल्पो दृष्टो यात्रमयामिपं. तदितं ह्यन्तता भूतं व्यवदीर्णं मनो मम, पितरं यो न पश्यामि नित्यं प्रियहिते रतम्. अम्बके नात्यगात्र झा व्याधिना मय्यन्नागते, धन्या रामादयः सर्वे यैः पिता संस्कृतः स्वयं. न नूनं मां महाराजः प्राप्तं जानाति कीर्तिमान्, उपजिग्रस्तु मां मूर्ध्नि तातः सन्नाम्य सत्वरं. क्व सपानि सुखस्पर्शस्तातस्या क्लिष्टकर्मणः, यो हि मां रजमाध्वस्तम् अर्था अर्भाक्षणं परिमार्जति. यो मे भ्राता पिता बन्धुस्यस्य दासोऽस्मि सम्मतः, तस्य मां शीघ्रमाख्याहि रामस्याकृष्टकर्मणः. पिता हि भवति ज्येष्ठो धर्ममार्यस्य जानतः, तस्य पादौ गृहीष्यामि सदि दीनानि गतिर्मम. धर्मविद्धर्मशीलश्च महाभागो दृढव्रतः, आर्ये किमब्रवीत् राजा पिता मे सत्यविक्रमः. गुरुरेकः प्रजानान्तु पिता मे सत्यविक्रमः, पश्चिमं साधु सन्देशम् इच्छामि श्रोतुमात्मनः. इति पृष्ट्वा यथा तत्त्वं कैकेयी वाक्यमब्रवीत्. रामेति राजा विलपन् हासीते लक्ष्मणेति च, स महात्मा परं लोकं गतो मतावरः. इति मां पश्चिमां वाचं व्याजहार पिता तव, कालधर्मं परिक्षिप्तः पाशैरिव महागजः. सिद्धातास्तु नरा रामम् आगतं सह सीतया, लक्ष्मणं च महाबाहुं द्रक्ष्यन्ति पुनरागतं. तच्छ्रुत्वा विषसा दैवं द्वितीया प्रियशासनात्, विषन्ना वदनो भूत्वा भूयः पप्रच्छ मातरम्. क्व
क्वचेदानीं स धर्मात्मा कौसल्यानन्दवर्धनः लक्ष्मणेन सह भ्रात्रा सीतया च समागतः तथा पृष्टा यथा न्यायम् आख्यातुम् आख्यातुम् उपचक्रमे मातास्य युगपद्वाक्यं विप्रियं प्रियशंसया स हि राजश्रुतः पुत्र चिरवासा महावनं दण्डकान् सह वैदेह्या लक्ष्मणानुचरो गतः तच्छ्रुत्वा भरतस्रस्तो भ्रातुश्चारित्रशङ्कया स्वस्य वंशस्य माहात्म्यात् प्रष्टुं समुपचक्रमे कच्चिन्न ब्राह्मणधनं हृतं रामेण कस्यचित् कच्चिन्नाढ्यो दरिद्रो वा वेना पापो विधिमितः कच्चिन्न परदारान् वा राजपुत्रोऽभिमन्यते कस्मात् स दण्डकारण्ये भ्राता रामो विवासिनः अथास्त चपला माता तत्स्वकर्म यथा ततं तेनैव स्त्री स्वभावेन व्याहर्तुम् उपक्रमम् एवमुक्ता तु कैकेयी भरतेन महात्मना उवाच वचनं दृष्टा वृत्तां पण्डितमानिनी न ब्राह्मणधनं किञ्चित् धृतं रामेण कस्यचित् कश्चिन्नाढ्यो दरिद्रो वा नीना पापो विहिमिनः न रामः परदारान् स चक्षुर्भ्यामपि पश्यति मया तु पुत्र श्रुत्वैव रामस्यैहाभिषेचनं याचितस्ते पिता राज्यं रामस्य च विवासनं स्वस्ववृत्तिं समास्थाय पिता ते तत् ताखरोन् रामस्तु सह सौमित्रिः प्रोषितः सह सीतया तमपश्यन्ति प्रियं पुत्रं महीपालो महायशाः पुत्रशोकपरिधृणः पञ्चन्वभुपप्येदिवान् त्वया त्विदानीं धर्मज्ञ राजत्वम् अवलम्ब्यताम् त्वत्कृते हि मया सर्वामिदमेवं विधं कृतं मा शोकं मा च सन्तापं धैर्यमाश्रय पुत्रक त्वत् दीना हि नगरी राज्यं चैतदनामयम् तत्पुत्र शीघ्रं विधिना विधिज्ञैर्वसिष्ठमुख्यैः सहितो द्विजेन्द्रैः सङ्काल्य राजनमदीन सत्त्वम् आत्मानमुर्व्यामभिषेचयस्व इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे द्विसप्ततितमः सर्गः